सुप्रभातं छात्राः। अद्य वयं सप्तमी कक्षायां संस्कृतिविषये अष्टादशपाठात् संख्याज्ञानं करिष्यामः। संस्कृतविषयं सर्वदा पठामः वयं, परञ्च अद्य संस्कृतविषये एव गणितविषयं पठिष्यामः। छात्राणां कृते गणितविषयः अति रुचिकरः इति अहं मन्ये। तदा आगच्छन्तु, अद्य वयं सर्वे संस्कृते गणितं पठामः। आगच्छन्तु। संस्कृते संख्याज्ञानम् एवमस्ति। लक्षं, 10 लक्षं, कोटि, 10 कोटि, अर्बुदं, 10 अर्बुदं, खर्वं, 10 खर्वं, नीलं, 10 नीलं, पद्मं, 10 पद्मं, शङ्खं, 10 शङ्खं। तदा लक्ष्यं कथं भवति, अस्य ज्ञानमपि आवश्यकं। छात्राः, सहस्रतः शतगुणनं लक्ष्यं भवति। छात्राः पश्यन्तु सर्वे, अत्र सहस्र गुणा शतम्, अर्थात सहस्रतः शतगुणनं, सहस्रतः शतगुणनं लक्ष्यं भवति इति ज्ञानम् अस्माभिः भवेत्। लक्ष्यम् इति हिंदी भाषायां 1 लाख। तदा लक्षतः 10 गुणनं, लक्षतः 10 गुणनं 10 लक्षं, 10 लाख। तदा लक्षतः शतगुणनं का संख्या, लक्षतः शतगुणनं का संख्या छात्राः, सा संख्या कोटि। लक्षतः शतगुणनं कोटि संख्या अस्ति। लक्षतः शतगुणनं कोटि, कोटि ही अर्थात हिंदी भाषायां 1 करोड़। तदा अग्रे कोटितः 10 गुणनं, कोटितः 10 गुणनं, अत्र आगच्छन्तु। कोटितः 10 गुणनं 10 कोटिः, अर्थात 10 करोड़। कोटितः शतगुणनं, कोटितः, अत्र करोड़ यानी संस्कृत भाषायां कोटिः इति लिखितं, गुणन शतम्, अर्थात कोटितः शतगुणनं, कोटितः शतगुणनं अर्बुदं भवति। छात्राः, अर्बुदम् इति 1 अरब। तदा अग्रे अर्बुदतः 10 गुणनं, अर्बुदतः 10 गुणनं। समीचीनतया पश्यन्तु छात्राः, अर्बुदतः 10 गुणनं, इकाई, धाई, सैकड़ा, हजार, 10,000, लाख, 10 लाख, करोड़, 10 करोड़, अरब। अरब इति अर्बुदं, संस्कृते किम् अर्बुदम्। अर्बुदतः 10 गुणनं 10 अरब, 10 अर्बुदम, अर्थात 10 अरब। अर्बुदतः शतगुणनं, अर्बुदतः शतगुणनं संस्कृते खर्वं भवति। हिंदी भाषायां 1 खरब। तदा छात्राः 10 अर्बुदः
तदग्रे का संख्या 10 अर्बुदतात् अग्रे खर्वम संख्या भवति छात्राः। खर्वतः शतगुणनम, खर्वतः शतगुणनम, खर्वतः अत्र खर्वम लिखितम शतगुणनम। यदा वयं खर्वम शत संख्यातः गुणनं कुर्मः तदा संख्या आगच्छति नीलम। छात्राः, वयं यदा खर्व संख्या लिखामः तत् शतं गुणनं कुर्मः चेत् तदा संख्यम आगच्छति नीलम, अर्थात एक नील। नीलतः शतगुणनम, नीलतः यदा वयं शतगुणनं कुर्मः तदा संख्या आगच्छति पद्मम, अर्थात एक पद्म। पद्मतः शतगुणनं यदा कुर्मः चेत् तदा संख्या आगच्छति छात्राः शंखम, अर्थात एक शंख। तदा पुनः पठामः। लक्षम 10 लक्षम, कोटि 10 कोटि, अर्बुदम 10 अर्बुदम, खर्वम 10 खर्वम, नीलम 10 नीलम, पद्मम 10 पद्मम, शंखम 10 शंखम इति संख्या दीर्घ संख्या ज्ञानम अस्माकं पाठ्यपुस्तके दत्तम अस्ति। छात्राः, भवन्तः समीचीनतया पठितवान् अधुनैव दीर्घ संख्या ज्ञानम। अहम आशा करोमि यत् भवन्तः दीर्घ संख्या ज्ञानम समीचीनतया पठितवान्। अधुना पूर्ण संख्या परिचयं कुर्मः। पूर्ण संख्या पुल्लिंगे स्त्रीलिंगे नपुंसकलिंगे भवति। पुल्लिंगे वयं पूर्ण संख्या लिखितुं शक्नुमः। प्रथमः, द्वितीयः, तृतीयः, चतुर्थः, पंचमः, षष्ठः, सप्तमः, अष्टमः, नवमः, दशमः। अग्रे एकादशः, द्वादशः, त्रयोदशः, चतुर्दशः, पंचदशः, षोडशः, सप्तदशः, अष्टादशः, एकोनविंशतिः, विंशतिः। तदा छात्राः, इस प्रकार से हम ये पुल्लिंग में संख्याएं पूर्ण संख्या लिख सकते हैं। स्त्रीलिंगे आगच्छतु। स्त्रीलिंगे प्रथमा, द्वितीया, तृतीया, चतुर्थी, पंचमी, षष्ठी, सप्तमी, अष्टमी, नवमी, दशमी, एकादशी, द्वादशी, त्रयोदशी, चतुर्दशी, पंचदशी, षोडशी, सप्तदशी, अष्टादशी, नवदशी और विंशी। अधुना नपुंसकलिंगे वदामः। प्रथमं, द्वितीयं, तृतीयं, चतुर्थं, पंचमं, षष्ठं, सप्तमं, अष्टमं, नवमं, दशमं। छात्राः, अग्रे अपि वक्तुं शक्नुमः। एकादशमः, एकादशमं, द्वादशमं, त्रयोदशमं, चतुर्दशमम् अपि वयं वक्तुं शक्नुमः। छात्राः, इस प्रकार से बच्चों हम संख्या ज्ञान संस्कृत में लिख सकते हैं। लक्षम इति लाख, कोटि इति करोड़, अर्बुदम इति अरब, खर्वम इति एक खरव, नीलम इति एक नील, पद्मम एक पद्म और शंखम इति एक शंख। छात्राः, भवन्तः अपि समीचीनतया संस्कृते दीर्घ संख्या लिखितुं शक्नुवन्ति इति अहम् आशां करोमि। तदा पूर्ण संख्या ज्ञानमपि भवन्तः कृतवान्। पूर्ण संख्या भवन्तः समीचीनतया स्मृत्वा आगच्छन्ति, लेखनस्य अभ्यासमपि करिष्यन्ति इति अहम् आशा करोमि। अग्रे अस्माकं पाठे अस्ति गुणनकोष्टकं। गुणनकोष्टकं किं भवति? सर्वे
भवन्तः गणितविषये गुणन ज्ञानं कुर्वन्ति एव। यथा 2 एकम 2, 2 दूनी 4, 2 तिया 6, 2 चौके 8, 2 पाँचे 10, 2 छिके 12, 2 सते 14, 2 आठे 16, 2 निमे 18, 2 दहे 20। एतादृशमेव वयं संस्कृते अपि गुणनकोष्ठकस्य ज्ञानं करिष्यामः अद्य। गुणनकोष्ठकं संस्कृते कथं भवति? अस्माकं श्वेतपट्टे लिखितम् अस्ति। भवन्तः समीचीनतया अस्य ज्ञानमपि करिष्यन्ति। अस्य ज्ञानम् अति सरलम् अस्ति। तथा च भवन्तः संस्कृतेः समीचीनतया गुणनकोष्ठम् आधार्य संस्कृतेः अग्रे समीचीनतया लिखितुं शक्नुवन्ति भवन्तः इति। अधुना वयं द्वितीय संख्यायाः ज्ञानं गुणनकोष्ठके करिष्यामः। अत्र लिखितम् अस्ति, आगच्छतु। प्रप्रथमं 10 संख्यापर्यन्तं द्वयोः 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 लिखितम् अस्ति। तदा 1 2 3 4 5 6 7 8 9 10 इति लिखितम् अस्ति। अधुना वयं यथा मया पूर्वं पठितं यथा 2 एकम 2, 2 गुणा 1 अर्थात 2। एवमेव संस्कृते अपि वदामः वयं द्वयोः एकम 2। सर्वे वदन्तु छात्राः, द्वयोः एकम 2, द्वयोः 2 4, द्वयोः 3 6, द्वयोः 4 8, द्वयोः 5 10, द्वयोः 6 12, द्वयोः 7 14, द्वयोः 8 16, द्वयोः 9 18, द्वयोः 10 20। छात्राः, एवमेव भवन्तः अपि समीचीनतया द्वयोः 3 4 5 7 8 इत्यादि आधारयित्वा अत्र पश्यन्तु। भवन्तः 3 संख्या यानी त्रयाणां लिखितम् अस्ति। त्रयाणां 1 3, त्रयाणां 2 6। अर्थात भवन्तः गणित संख्यायां गणिते भवन्तः 3 1 3, 3 दूनी 6, 3 तिया 9, 3 चौके 12, 3 5 15 एवमेव लिखति इति अहम् आशां करोमि। तदेव भवन्तः संस्कृते अपि लिखितुं शक्नुवन्ति। त्रयाणाम् 1 3, त्रयाणां 2 6, त्रयाणां 3 9, त्रयाणां 4 12। एवमेव चतुर्णाम् 1 4, चतुर्णां 2 8, चतुर्णां 3 12, चतुर्णां 4 16, चतुर्णां 5 20, चतुर्णां 6 24, चतुर्णां 7 28, चतुर्णां 8 32, चतुर्णां 9 36, चतुर्णां 10 40। छात्राः, भवन्तः समीचीनतया पुस्तकात् दृष्ट्वा समीचीनतया गुणनकोष्ठकं स्मरणं कर्तुं शक्नुवन्ति। अत्र पञ्चानां षण्णां सप्तानां अष्टानां गुणनकोष्ठकं दत्तमस्ति पुस्तिकासु। नवानां दशानां 10 पर्यन्तं गुणनकोष्ठकम् अस्ति। तदा भवन्तः पुस्तकं पठित्वा तथा च श्वेतपट्टे मया लिखितम् अस्ति एवमेव अपि भवन्तः समीचीनतया द्वयोः त्रयाणां चतुर्णाम् इति कृत्वा भवन्तः गुणनकोष्ठकं ज्ञानं कर्तुं शक्नुवन्ति। छात्राः, गुणनकोष्ठकस्य ज्ञानम् अति सरला अस्ति। भवन्तः समीचीनतया पिपासया ज्ञानपिपासया भूत्वा
अस्य गुणनकोष्ठकस्य ज्ञानं कर्तुं शक्नुवन्ति। अद्य दीर्घसंख्याज्ञानं, पूर्णसंख्याज्ञानं तथा च गुणनकोष्ठकस्य ज्ञानम् अद्य वयं कृतम्। अस्माकम् अष्टादशपाठे पूर्णसंख्याज्ञानं, दीर्घसंख्याज्ञानं तथा च गुणनकोष्ठकस्य ज्ञानं भवदर्थे अस्मिन् पाठे अस्ति। भवन्तः समीचिन्त्य पुस्तकं दृष्ट्वा अस्य पाठस्य ज्ञानं करिष्यन्ति एव इति अहम् आशान्वितो अस्मि। तथा च अस्य पाठस्य भवन्तः समीचिन्त्य प्रश्ननिर्माणमपि कर्तुं शक्नुवन्ति। यथा लक्षतः 10 गुणनं का संख्या, लक्षतः 10 गुणनं का संख्या, तदा लक्षतः 10 गुणनं 10 लक्षं, लक्षतः 10 गुणनं 10 लक्षं, कोटितः 10 गुणनं 10 कोटिः, अर्बुदतः 10 गुणनं 10 अर्बुदम्, अर्बुदतः 100 गुणनं का संख्या भवति। एवमेव प्रश्ननिर्माणं कर्तुं शक्नुमः वयम्। अर्बुदतः 100 गुणनं का संख्या भविष्यति, अर्बुदतः 100 गुणनं खर्वं भविष्यति, खर्वतः 100 गुणनं का संख्या भवति, खर्वतः 100 गुणनं नीलम् इति संख्या भवति। तदा छात्रा अद्य संख्याज्ञानम् इति पाठात् अद्य मया पाठितं, भवन्तः समीचिन्त्य पठितवान् अपि। तदा अहम् आशा करोमि यत् भवान् समीचिन्त्वा पाठं पठित्वा स्मारयित्वा श्वः आगमिष्यति। धन्यवादः, साधुवादः।